जयति गिरिसुतायाः कामसन्तापवाहिन्युरसिरसनिषेकश्चान्दनश्चन्द्रमौलिः तदनुज विजयन्ते कीर्तिभाजां कवीनां सकृदमृतबिन्दुश्चन्दिनो वाग्विलासाः जयति मधुसहायः सर्वसंसारवल्ली जननजरठकन्दः कोऽपि कन्दर्पदेवः तदनु पुनरपाङ्गोत्सङ्गसञ्चारितानां जयति तरुणयोषिल्लोचनानां विलासः अगाधान्तः परिस्पन्दं विबुधानन्दमन्दिरं वन्दे रसान्तरप्रौढं स्रोतः सारस्वतं वहत् प्रसन्नाः कान्तिहारिण्यो नानाश्लेषविचक्षणाः भवन्ति कस्यचित् पुण्यैर्मुखे वाचो गृहे स्त्रियः किं कवेस्तेन काव्येन किं काण्डेन धनुष्मतः परस्य हृदये लग्नं न घूर्णयति यच्छिरः अप्रगल्भाः पदान्यासे जननी रागहेतवः सन्त्येके बहुलालापाः कवयो बालका इव अक्षमालापवृत्तिज्ञा कुशासनपरिग्रहा ब्राह्मीव दौर्जनी संसद् वन्दनीया समेखला रोहणं सूक्तरत्नानां वृन्दं वन्दे विपस्थितां यन्मध्यपतितो नीचः काचोत्युच्चैर्मणीयते अत्रिजातस्य या मूर्तिः शशिनः सज्जनस्य च कसा वैरात्रिजातस्य तमसो दुर्जनस्य च निश्चितं ससुरः कोऽपि न कुलीनः समे मतिः सर्वथा सुरसम्बद्धं काव्यं यो नाभिनन्दति सदूषणापि निर्दोषा सखरापि सुकोमला नमस्तस्मै कृतायेन रम्या रामायणी कथा व्यासः क्षमाभृतां श्रेष्ठो वन्द्यः स हिमवानिव सृष्टा गौरीदृशीयेन भवे विस्तारि भारता कर्णान्तविभ्रमभ्रान्तकृष्णार्जुनविलोचना करोति कस्य नाह्लादं कथाकान्तेव भारती सस्वद्बाणद्वितीयेन नमदाकारधारिणा धनुषेव गुणाढ्येन निःशेषो रञ्जितो जनः इत्थं काव्यकथा कथानकरसैरेषां कवीनाममी विद्वांसः परिपूर्णकर्णहृदया कुम्भाः पयोभिर्यथा वाच्यो वाच्यविवेकविप्लवधियां दृग्विधामादृशां लप्स्यन्ते क्व किलावकाशमथवा सर्वं सहा सूरजः वाचः काठिन्यमायान्ति भङ्गश्लेषविशेषतः नोद्वेगस्तत्र कर्तव्यो यस्मान्नैको रसः कवेः काव्यस्याम्रफलस्येव कोमलस्येतरस्य च बन्धच्छायाविशेषेण रसोऽप्यन्यादृशो भवेत् अस्ति समस्तमुनिमनुजवृन्दवृन्दारकवन्दनीयपादारविन्दस्य भगवतो विधेर्विश्वव्यापि व्यापारपारवश्यादवतीर्णस्य संसारचक्रे क्रतुक्रियाकाण्डशौण्डस्य शाण्डिल्यनाम्नो महर्षेर्वंशः श्रूयन्ते च यत्र श्रवणोचिताश्चन्दनपल्लवा इव केचिदनूचानाः शुचयः सत्यवाचो विरञ्चिवर्चसोर्चनीयाचारा ब्रह्मविदो ब्राह्मणाः पुण्यजनाश्च न च ये लङ्कापुरुषाः ससूत्राश्च न च ये लम्पटाः प्रसिद्धाश्च न च ये लम्पाकाः कामवर्षाश्च न च ये लङ्घनाः सन्मार्गस्य नववयसोऽपि न च ये लम्बालकाः महाभारतिकाश्च न च ये रङ्गोपजीविनः सेविताप्सरसोऽपि न च ये रम्भयान्विताः किं बहुना जानन्ति हि गुणान् वक्तुं तद्विधा एव तादृशां वेत्ति विश्वम्भराभारं गिरीणां गरिमाश्रयं तेषां वंशे विशदयशशां श्रीधरस्यात्मजो देवादित्यः स्वमतिविकशद्वेदविद्याविवेकः
उत्कल्लोलां दिशि दिशि जनाः कीर्तिपीयूषसिन्धुम् यस्याद्यापि श्रवणपुटकैः पूणिताक्षाः पिबन्ति तैस्तैरात्मगुणैर्येन त्रिलोक्यास्तिलकायितम् तस्मादस्मि सुतो जातो जाड्यपात्रं त्रिविक्रमः सोऽहं हंसायितुं मोहाद्वकः पङ्गुर्यथेच्छति मन्दधीस्तद्वदिच्छामि कविवृन्दारकायितुम् भङ्गश्लेषकथाबन्धं दुष्करं कुर्वता मया दुर्गस्तरीतुमारब्धो बाहुभ्यामंहसां पतिः उत्फुल्लगल्लैरालापाः क्रियन्ते दुर्मुखैः सुखम् जानाति हि पुनः सम्यक् कविरेव कवेश्रमम् सङ्गता सुरसार्थेन रम्या मे रुचिराश्रया नन्दनोद्यानमालेव स्वस्थैरालोक्यतां कथा उदात्तनायकोपेता गुणवद्वृत्तमुक्तका चम्पूश्च हारयष्टिश्च केन न क्रियते हृदि अस्ति समस्तविश्वम्भरा भोगभास्वल्ललामलीलायमानः समानः सेव्यतया नाकलोकस्य ग्राम्यकविकथाबन्ध इव नीरसस्य मनोहरः भीम इव भारतालङ्कारभूतः कान्ताकुचमण्डलस्पर्श इवाग्रणीः सर्वविषयाणाम् अनधीतव्याकरण इव अदृष्टप्रकृतिनिपातोपसर्गलोपवर्णविकारः पशुपतिजटाबन्ध इव विकसितकनककमलकुवलयोच्छलितरजः कुञ्जपिञ्जरितहंसावतंसया प्रचुरचलच्चकोरचक्रवाककारण्डवमण्डली मण्डिततीरया भगीरथभूपालकीर्तिपताकया स्वर्गगमन सोपानवीथीयमान रिङ्गत्तरङ्गया गङ्गया पुण्यसलिलैः प्लावितश्चन्द्रभागालङ्कृतैकदेशश्च सारः सकलसंसारचक्रस्य शरण्यः पुण्यकारिणाम् आरामो रामणीयक कदलीवनस्य धाम धर्मस्य आस्पदं सम्पदाम् आश्रयः श्रेयसाम् आकरः साधुव्यवहाररत्नानाम् आचार्यभवनम् आर्यमर्यादोपदेशानाम् आर्यावर्तो नाम देशः यस्मिन् अनवरत धर्मकर्मोपदेश शान्त समस्त व्याधि व्यतिकराः पुरुषायुषजीविन्यः सकल संसार सुखभाजः प्रजाः तथा हि कुष्ठयोगो गान्धिकापणेषु स्फोटप्रवादो वैयाकरणेषु सन्निपातः तालेषु ग्रहसङ्क्रान्तिर्ज्योतिषशास्त्रेषु भूतविकारवादः सांख्येषु क्षयस्तिथिषु गुल्मवृद्धिर्वनभूमिषु गलग्रहाः मत्स्येषु गण्डकोत्थानं पर्वतवनभूमिषु शूलसम्बन्धश्चण्डिकायतनेषु दृश्यते न प्रजासु यत्र चतुरगोपशोभिताः सङ्ग्रामा इव ग्रामाः तुङ्गसकलभवनाः सर्वत्र नगा इव नगरप्रदेशाः सदाचरणमण्डनानि नूपुराणीव पुराणी सदानभोगाः प्रभञ्जना इव जनाः प्रियालपनसाराणि यौवनानि इव वनानि विटपिहिताश्चेटिका इव वाटिकाः निर्वृत्तिस्थानानि सुकलत्राणि इव इक्षुक्षेत्रसत्राणि जलाविलक्षणाः पशुपुरुषा इव अप्रमाणास्तडागभागाः कुपितकपिकुलाकुलिता लङ्केश्वरकिङ्करा इव भग्नकुम्भकर्णघनस्वापाः कूपाः तीव्रोधसः सरित इव गावः सतीव्रतापदोषाः सूर्यद्युतय इव कुलस्त्रियः यत्र च मनोहारिसारसद्वन्द्वास्तत्पुरुषेण द्विगुणा चाधिष्ठिताः कादम्बरी गन्त्यबन्धा इव दृश्यमान बहुव्रीहयः केदाराः किं बहुना नास्ति सा नगरी यत्र न वापि न पयोधरा दृश्यते न च यत्र स्त्री न वापि न पयोधरा अपि च भवन्ति फाल्गुने मासि वृक्षशाखा विपल्लवाः जायन्ते न तु लोकस्य कदापि च विपल्लवाः यत्र सौराज्यरञ्जितमनसः सकलसमृद्धिवर्धितमहोत्सवपरम्परारम्भनिर्भराः सततमकुलीनं कुलीनाः प्राप्तविमानमप्राप्तविमानभङ्गाः कतिपय सुविराजितमनेकवसवः समुपहसन्ति स्वर्गवासिनं जनं जनाः कथञ्चासौ स्वर्गान्न विशिष्यते यत्र गृहे गृहे गौर्यः स्त्रियः महेश्वरो लोकः
सश्रीका हरयः पदे पदे धनदाः सन्ति लोकपालाः केवलं न सुराधिपो राजा न च विनायकः कश्चित् यत्र चलता सम्बन्धः कलिकोपक्रमश्च पादपेषु दृश्यते न पुरुषेषु यत्र चमरकवार्ता परमहिमोपघातश्च तुहिनाचलस्थलेषु श्रूयते न प्रजासु यश्च नीतिमत्पुरुषाधिष्ठितोऽप्यनीतिः सवटोऽप्यवटसङ्कुलः कारूपयुतोऽप्यगतरूपशोभः यत्र च गुरुव्यतिक्रमं नक्षत्रराशयः मात्राकलहं लेखशालिकाः मित्रोदयद्वेषमुलूकाः अपत्यत्यागं कोकिलाः बन्धुजीवविघातं ग्रीष्मदिवसाः कुर्वन्ति न जनाः किं बहुना देशः पुण्यतमोद्देशः कस्यासौ न प्रियो भवेत् युक्तोऽनुक्रोशसम्पन्नैर्योजनैरिव योजनैः तस्य विषयस्य मध्ये निषधो नामास्ति जनपदः स्थितः तत्र पुरी पुरुषोत्तमनिवासयोग्यास्ति निषधे जननीतिमुदितमनसा सततं सुस्वामिना कृतानन्दा सा नगरी नगतनया गौरीव मनोहरा भाति यस्यामभ्रं लिहेन्द्रनीलशालशिखरसहस्रनिभृतां सुजालबालशाद्बलाङ्कुर अग्रग्रासलालसाः स्खलन्तः खे खेदयन्ति मध्ये दिनं सादिनं रविरथतुरङ्गमाः यस्याञ्च स्फटिकमणिशिला निबद्ध भवन प्राङ्गण गतासु सञ्चरद् गृहिणी चरणालक्तक पदपङ्क्तिषु पतन्ति निर्मल सलिलाभ्यन्तर तरुणारुण कमलाकाङ्क्षया मुग्ध मधुप पटलानि यस्याञ्च विविध मणि निर्मित वास भवन भव्य भित्तिषु सच्छासु स्वां छायामवलोकयन्त्यः कृता परस्त्री शङ्काः कथमपि प्रत्यानीयन्ते प्रियैः प्रियतमाः यस्याञ्च दिव्यदेवकुलालङ्कृताः स्वर्गा इव मार्गाः सततमपां सुवसनाः सागरा इव नागराः समत्तवारणानि वनानीव भवनानि सुरसेनान्विताः स्वर्गभूपा इव कूपाः अधिकन्धरो देशमुद्भासयन्तो हारा इव विहाराः यस्याञ्च बहुलक्षणाः सुधावन्तो दृश्यन्ते अन्तः प्रचुराः प्रासादाः बहिश्च वारणेन्द्राः सुशोभितरङ्गाः समालोक्यन्तेऽन्तः सङ्गीतशाला बहिश्च क्रीडा कमल दीर्घिकाः बहुधान्यनिरुद्धाः कथमप्यधिगम्यन्तेऽन्तः पुण्यस्त्रियो बहिश्च क्षेत्रभूमयः नानाशुकविभूषणाः शोभन्तेऽन्तः सभाः बहिश्च सहकारवनराजयः ससौगन्धिकप्रसारा विराजन्तेऽन्तर्विपणयो बहिश्च सलिलाशयाः किं बहुना भूमयो बहिरन्तश्च नानारामोपशोभिताः कुर्वन्ति सर्वदा यत्र विचित्रवयसां मुदम् यस्यां च भक्तभाजो देवतायतनेषु देवताः सन्निधाना दृश्यन्ते हट्ठेषु वणिज्जनाः अक्षरसावधाना कविगोष्ठीषु कवयो विलोक्यन्ते द्यूतस्थानेषु द्यूतकाराः कान्तारागप्रियाः करिणो राजद्वारेषु सञ्चरन्ति वेश्याङ्गणेषु भुजङ्गाः यस्याञ्च चतुरुदधिवेला विराजित सकलधरा चक्रचूडामणौ मणिकर्म निर्मित रम्य हर्म्यतया सुरपतिपुरी पराभवकारिण्याम् अव्यय भावो व्याकरणोपसर्गेषु न धनिनां धनेषु दानविच्छित्तिः उन्माद्यत् करिकपोलमण्डलेषु न त्यागिगृहेषु भोगभङ्गो भुजङ्गेषु न विलासि लोकेषु स्नेहच्छयो रजनि विराम विरमत् प्रदीप पात्रेषु न प्रतिपन्न जन हृदयेषु कूटप्रयोगो गीततान विशेषेषु न व्यवहारेषु वृत्तिकलहो वैयाकरणच्छात्रेषु न स्वामिभृत्येषु स्थानकभेदश्चित्रकेषु न तत्पुरुषेषु किं बहुना त्रिदिवपुरसमृद्धि स्पर्धया भान्ति यस्यां सुरसदन शिखाग्रे श्वग्रह ग्रन्थिनद्धाः नभसि पवनवेल्लत्पल्लवैरुल्लसद्भिः परममिह वहन्त्यो वैभवं वैजयन्त्यः अपि च चार्वी सदा सदाचार सज्ज सज्जन सेविता नगरी नगरी यस्याः संपदा सा विवर्जिता तस्यामासीन् निज भुज युगल बल विदलित सकल वैरि वृंद सुंदरी नेत्र नीलोत्पल गलद वहल बाष्प पूर प्लवमान प्रताप राजहंसः सकल जलनिधि वेला निखात कीर्ति स्तंभ भूषित भुवन वलयः विश्वंभरा भोग इव बहुधारण क्षमः प्रासाद इव नवसुधाहारी
रविरिव अनेकधामाश्रयः दनुजलोक इव सदानवः स्त्रीजनस्य वसिष्ठ इव विश्वामित्रत्रासजननः जनमेजय इव परीक्षितनयः परशुराम इव परसुभाषितः राघव इव अलघुकोदण्डभङ्गरञ्जितजनकः सुमेरुरिव जातरूपसम्पत्तिः तुहिनाचल इव पुण्यभागीरथी सहितः चिन्तामणिः प्रणयिनाम् अग्रणीः साङ्ग्रामिकाणाम् उपाध्यायोऽध्ययनविदाम् आदर्शो दर्शनीयानाम् आचार्यः शौर्यशालिनाम् उपदेशकः शस्त्रशास्त्रस्य परिवृढो दृढप्रहारिणाम् अग्रगण्यः पुण्यकारिणाम् अपश्चिमो विपश्चिताम् अपाश्चात्यस्त्यागवताम् अचरमश्चातुर्याचार्याणाम् अपर्यन्त भूभाराधारस्तम्भभूत भुजकाण्डकीलित शालभञ्जिकायमान विजयश्रीः श्रीवीरसेन सूनुः समस्त जगत् प्रासाद शिरः शेखरीभूतकान्तकीर्तिध्वजो राजा राज्यलक्ष्मी करेणुका चापल संयमन शृङ्खलः खलवृन्दकन्दल दावानलो नलो नाम यस्य इन्दुपुन्दकुमुदकान्तयः सकललोककर्णप्रियातिथयो गुणाः सततमेक ब्रह्माण्ड सम्पुट संकीर्ण निवास व्यसन विषादिनः पुनरनेक ब्रह्माण्ड कोटि घटनामभ्यर्थयमाना इव भगवतो विश्वसृजः कमल संभवस्य कर्णलग्नाः स्वर्गलोकमधिवसन्ति स्म यस्मिंश्च जनित जनानन्दे नन्दयति मेदिनी गीतेषु जाति संकराः तालेषु नानालय भंगाः नृत्येषु विषमकरण प्रयोगाः वाद्येषु दण्डकर प्रहाराः पुण्यकर्मारम्भेषु प्रबन्धाः सारिद्यूतेषु पाशप्रयोगाः पुष्पितकेतकेषु हस्तच्छेदाः न्यग्रोधेषु पादकल्पनाः कञ्चुकमण्डनेषु नेत्रविकर्तनानि आसन् न प्रजासु यश्च गोप्यन्यादृश एव लोकपालः तथा हि अपूर्वो विबुधपतिः अदण्डकरो धर्मराजः अजगन्यः प्रचेताः अनुत्तरो धनदः येन प्रचण्डदोर्दण्डमण्डपमण्डली विश्रान्त विजयश्रिया श्रवणोत्पलदलायमानमानिनी मानलुण्टाकलोचनेन पृथ्वी प्रिया च कामरूपधारिणी सा तेन भक्ता यस्याः सकलजनमनोहारि विशेषकं पृथुललाटमण्डलम् अभिलषणीयकान्तयः कुन्तलाः श्लाघनीयो नाशिक्यभागः बहुलवलीकः सरोमालिकालङ्कारश्च मध्यदेशः प्रकटितकामकोटिविलासः काञ्चीप्रदेशः किं बहुना यस्याः कृष्णा गुरुचन्दनामोद बहुलकुचाभोगभूषणा नृत्यतीवाङ्गरङ्गे रमणीयतया निरुपमा नवा यौवनश्रीः किञ्चान्यत् अन्य एव नवावतारः स कोऽपि पुरुषोत्तमो यो नमीनरूप दूषितः नाङ्गीकृत विश्वम्भरा भारोऽपि कूर्मीकृतात्मा न वराह वपुषा क्लेशेन पृथ्वीं बभार न च नरसिंहः समुत्सन्न हिरण्यकशिपुः न बलिराज बन्धन विधौ वामनो दैन्यमकरोत् नापि रामो लङ्केश्वर श्रियमपाहरत् नापि बुद्धः कल्किकुलावतारी किं बहुना धन्यास्ते दिवसाः स येषु समभूद्भूपालचूडामणिर् लोकालोकगिरीन्द्रमुद्रितमही विश्रान्तकीर्तिर्नला लोकास्तेऽपि चिरन्तनाः सुकृतिनस्तद्वक्त्रपङ्केरुहे यैर्विस्फारितनेत्रपत्रपुटकैर्लावण्यमास्वादितम् अपि च ये कुन्दद्युतयः समस्तभुवनैः कर्णावतंसीकृताः यैः सर्वत्र शलाकयैव लिखितैर्दिग्दीप्तयश्चित्रिताः यैर्वक्तुं हृदि कल्पितैरपि वयं हर्षेण रोमाञ्चितास्तेषां पार्थिवपुङ्गवस्वमहतां एको गुणानां निधिः यस्य च युधिष्ठिरस्यैव न क्वचिदपार्थो वचनक्रमः मरुमण्डलमिवापापं मानसं महानसमिव सूपकारसारं कर्म कार्मुकमिव सत्कोटिगुणं दानं दानवकुलमिव दृष्टविषपर्वोत्सवं राज्यं
राजीवमिव भ्रमरहितं सर्वदा हृदयं यश्च परमहेलाभिरतोऽप्यपारदारिकः शान्तनुतनयोऽपि न कुरूपयुक्तः किं बहुना सदा हंसाकुलं बिभ्रन्मानसं प्रचलज्जलं भूभृन्नाथोऽपि नो याति यस्य साम्यं हिमाचलः अपि च नक्षत्रभूः क्षत्रकुलप्रसूतेर्युक्तो न भोगैः खलु भोगभाजः सुजातरूपोऽपि न याति यस्य समानतां काञ्चन काञ्चनाद्रि तस्य च महामहीपतेः अस्ति स्म प्रशस्तिस्तम्भः सकलश्रुतिशास्त्रशासन अक्षरमालिकानां न्यग्रोधपादपः पुण्यकर्मप्ररोहाणाम् आकरः साधुव्यवहाररत्नानाम् इन्दुः पार्थिव नीतिज्योत्सनायाः कन्दः सकलकलाङ्कुरकलापस्य सागरः समस्तपुरुषगुणमणीनाम् आलानस्तम्भश्चपलराज्यलक्ष्मीकरेणुकायाः सकलभुवनव्यापारपारावार नौकर्णधारः कुशेषयखण्डमण्डितबुधाम्भोनिधिदिण्डीरपिण्डपाण्डुरयशः कुशेषयखण्डमण्डितसकलसंसारसराः सरागीकृतसमस्तपार्थिवानुजीवी जीवितसमः प्राणसमः हृदयसमः शरीरमात्र भिन्नो द्वितीय इवात्मा कुलक्रमागतः संक्रान्तिदर्पणः सुखदुःखयोः स्वभावानुरक्तः शुचिः सत्यपूतवाक् कृतज्ञः ब्राह्मणः सालङ्कायनस्य सूनुः श्रुतशीलो नाम महामन्त्री मित्रं च मन्त्री च सुहृत्प्रियश्च विद्यावयःशीलगुणैः समानः बभूव भूपस्य सतस्य विप्रो विश्वम्भराभारसः सहायः अपि च ब्रह्मण्योऽपि ब्रह्मवित्तापहारी स्त्रीयुक्तोऽपि प्रायसो विप्रयुक्तः सद्वेषोऽपि द्वेषनिर्मुक्तचेताः को वा तादृग्दृश्यते श्रूयते वा अथ स पार्थिवः तस्मिन्नमात्ये परिजन परिवृढे प्रौढ प्रेमणि निगूढमन्त्रे मन्त्रिणि तृणीकृतस्त्रैण विषयरसे सौराज्य रागजनने जननीयमाने जनस्य सर्वोपधा शुद्ध बुद्धौ निधाय राज्य प्राज्य चिन्ताभारम् अभिनव यौवनारम्भ रमणीये रम्य रमणी जन नयन हृदय प्रिये प्रियंगुभासि जित मदन महस्यपहसित सुरासुर सौभाग्य यशसि विस्मापित समस्त जन मनसि लसल्लावण्य पुंज पराजित सकल समुद्रांभसि कांति कटाक्षित चंद्रमसि वयसि वर्तमानो मानित मानिनी जन यौवन सर्वस्वः स्वयमनवरतन् सकल संसार सुख संदोहमन्वभूत् तथा हि कदाचित् अनुत्पन्न विषमरण भयो गरुण इव अहितापकारी हरिवाहन विलासम करो कदाचित् चंद्रमौलिरिव मदन बाणासनाति मुक्त शर संच्छादितायां पर्वत भुवि विचहार कदाचिदच्युत इव शिशिर कमलाकरावगाहनोत्पन्न पुलक कूरकित तनुः अनंत भोग भाग सुखमन्वतिष्ठत् कदाचिन्नलिन योनिरिव राजसभावस्थितः प्रजा व्यापारमचिन्तयत् कदाचिन्मयूर इव कान्तोन्नमत्पयोधर मण्डली विलासेन हर्षमभजत् कदाचिन्नक्षत्रराशिरिव अश्विन्या सेनया समन्वितो मृगानुसारी बहुशः बभ्राम कदाचित् आञ्जनेय इव अक्षविनोदमन्वतिष्ठत् कदाचित् वानरेश्वर इव सुग्रीवो वैदेहीति ब्रुवाणस्य अलघुकाकुत्स्थस्य अर्थिनः प्रार्थना क्रियतां सफलेति वानरपुङ्गवान् आदिदेश कदाचिन् मकरकेतन इव सुमनसो मार्गणान् विधाय सगुणं कर्णपूरी चकार कदाचिदम्भोनिधिरिव उच्चैः स्तननाभिरम्याः कृतानिमेषमथन विभ्रमाः सकन्दर्पाः शिशेवे वेलाविलासिनीः कदाचित् दशरथ इवायोध्यां पुरी स्थितः सुमित्रोपेतो रममाण राम भरत प्रेक्षणेन क्षणमाह्लादमन्वभूत्
एवमस्य सकलजीवलोकसुखसन्तानमनुभवतो यान्ति दिनानि अथ कदाचिदुन्नमत्पयोधरान्तरपतद्धारावली कमलदलाकान्तनयनाः सुरचापचक्रवक्रभुवः विद्युन्मणिमेखलालङ्कारधारिण्यः शिञ्जानामुक्तकलहंसकाः प्रौढकरेणुसञ्चारहारिण्यः कम्रकन्धराः तिरस्कृतशशाङ्ककान्तिकलापोच्चमुखमण्डलाः सकलजगज्जेगीयमानगुणमिमम् अनुपमरूपलावण्यराशिराजितं राजानम् अवलोकयितुम् इव अवतरन्ति स्म वर्षाः। यत्र च आकर्ण्यस्मरयौवराज्यपटहं जीमूतनूत्नध्वनिं नृत्यत्केकिकुटुम्बकस्य ददतं मन्द्रां मृदङ्गक्रियाम् उन्मीलन्नवनीलकन्दलदलव्याजेन रोमाञ्चिता हर्षेणेव समुच्छ्रिता वसुमती दद्रे शिलीन्ध्रध्वजान्। अपि च पर्णैः कर्णपुटायितैर्नवरसप्राग्भारविस्फारितैः शृण्वन्तो मधुरं द्युमण्डलमिलन्मेघावलीगर्जितम् शाखाग्रग्रथमानसौरभभरभ्रान्तालिपालिध्वजा स्तूषेणेव वहन्ति पुष्पफुलकं धाराकदम्बद्रुमाः। अथ क्रमेण नीरं नीरजनिर्मुक्तं नीरजस्कं पुष्पस्थलं जातं जातिलता पुष्पगन्धान्धमधुपं वनम्। अपि च धुतकदम्बकदम्बकनिष्पतन्नवपरागपरागममन्तरा ऋततुषारतुषारतिरागिनां प्रियतमा मरुतो मरुतो वपुः। ततश्च तिरस्कृततरणित्विषि विगलद्वारि विप्रुषि शान्तचातकतृषि निर्वाणवारणवपुषि आनिनी मानग्रह ग्रन्थिमुषि जनित जवासकशुषि विधव वधू विद्विषि वर्धित मण्डूकतृषि मुद्रित चन्द्रमसि विद्राण पंकज सरसि स्वाधीन प्रिय प्रेयसी प्रोषित कलहंस वयसि नष्ट नक्षत्र मंडल महसि मेचकित नभसि निष्पतन्नीप रजसि स्फुट कुटज रजः पुंज पिंजरिताष्टदिग्भासि भासुर सुरचाप चक्रभृति मयूर मदकृति महिष शोष हृति विस्तरत् सरिति शाद्वल हरिति विद्योतमान विद्युति वहन मंद मेघंकर मरुति हृष्यत् कृषाण योषिति पुष्यत् केतकी गंधपान मत्त मधुकृति प्रोद्भूत भूरुहि दरिद्र निद्राद्रुहि सगर्व गोदुहि कदम्ब स्तंभालंबि मधुलिहि मुदित मदनाट्टहासायमान घननादमुचि पच्यमान जंबू फल श्यामलित वनांतर रुचि रचित पांथ सार्थ शुचि श्रूयमाण मद मधुर मयूर वाचि विनिद्र कोशातकी शालिनी यूथिका जालिनी नवमालिका मालिनी कंदल भाजी पच्यमान जंबू तरुवन राजि भ्राजि भिक्षाक्षण क्षपित परिभ्राजि शांत सारंग रुचि नीड निर्माणाकुल बलिभुजि सांद्रेन्द्र गोपयुजि च्योतत्तमाल धारागृह सदृशि श्यामायमान दश दिशि दिवापि श्रूयमान रजनि शंकाकुल चक्रवाक चक्रकृषि शकट संचार रुधि पल्लवित वीरुधि विश्रांत जिष्णुक्ष्मापालयुधि क्षीणोक्षक्षुधि क्षीर समुद्र निद्राण बाण बाहुच्छिदि सिंधुरोधोभिधि दवदहन नुदि विरहि मनस्तुदि जनित जनमुदि तापिच्छायानुच्छेदिनि छन्न कुटी मध्य वध्यमान वाजिनि विकसित बकुल वन विराजिनि क्षीर सीमंतित ग्राम सीमनि विजयमान मनोजन्मनि जाते जगज्जीविनि जीमूत समये कदाचिदनंभसि दिवसे मृगया वनपालकः प्रविश्य राजानं विज्ञापयामास। देव किं स्यादञ्जन पर्वतस्फटिकयोर्द्वन्द्वं दधद्दीर्घयोरम्भो मेदुरमेघ एष किमुत श्लिष्यद्बलाकाद्वया शून्यः किन्नु करेण कुञ्जर इति भ्रान्तिं समुत्पादयन्
दंष्ट्राद्वन्द्वकरालकालवदनः कोलः कुतोऽप्यागतः ततश्चासौ हिन्दन् कन्दकसेरुकन्दलभृतस्निग्धप्रदेशान् भुवो भञ्जन्नञ्जनशैलशृङ्गसदृशः फुल्लल्लतामण्डपान् नन्दं मन्दरलीलयाभिसदृशं मत्नं सलीलासरः क्रोडः क्रीडति भाययन्निव भवत्क्रीडावने रक्षकान् राजा तु तदा कर्ण्यचिन्तितवान् अच्छाच्छैः सुकपिच्छगुच्छहरितैश्छन्नावनान्तास्तृणैः सेव्याः सम्प्रति सान्द्रचन्द्रकिकुलैरुत्ताण्डवैर्मण्डिताः येषु क्षीरविपाण्डुपल्लवपयः कल्लोलयन्तो मनाद्वातावान्ति विनिद्रकेतकवनस्कन्धे लुठन्तः शनैः माद्यन्ति च तेषु सम्प्रति प्रोथिनः तद्युज्यते विहर्तुम् इत्यवधारयन् आहूय बाहुकनामानं सेनापतिमादिदेश भद्र द्रुतमनुष्ठीयताम् समादिश्यन्तां कृतवैरिविपत्तयः पत्तयः पर्याण्यन्तां मनस्तुरगास्तुरगाः सज्जीक्रियन्तां निजवेगनिर्जितमातरिश्वानः समारोप्यन्तामपनीता हितायुंषि धनूंषि गृह्यन्तां निरमथितप्रोथियूथपाशाः पाशाः इति। अथ मौलिमिलन्मुकुलितकरकमलयुगलेन सेनापतिना यदा ज्ञापयति देवाः इत्यभिधाय त्वरया तथा कृते सति स्वयमपि निर्मान् सम्मुखमण्डले परिमितं मध्ये लघुं कर्णयो स्कन्दे बन्धुरमप्रमाणमुरसि स्निग्धं चरोमोद्गमे मीनं पश्चिमपार्श्वयोः पृथुतरं पृष्ठे प्रधानं जवे राजा वाजिनमारुरोह सकलैर्युक्तं प्रशस्तैर्गुणैः आरुह्य च क्रमेण कार्दमिककर्पटावनद्धमूर्धजैर्दण्डखण्डपाणिभिः क्रूरकर्मोचिताकारैर्वागुरावाहिभिरनन्तैः कृतान्तदूतैरिव पाशहस्तैः पापर्धिकैरनुगम्यमानः दूरादुन्नमितकन्धरैस्तथोर्ध्वकर्णसङ्कुटैः अकाण्डोड्डीनप्राणैरिव वनप्राणिभिराकर्ण्यमान हर्षितहयह्रेषारवः पवनकम्पिततरुशाखाग्रपल्लवव्याजेन दूरादेव उच्छिप्तहस्ताभिः उड्डीयमान शकुनिकुलकोलाहलच्छलेन भयान्निवार्यमान इव वनदेवताभिः अभिमुखागतैरुन्मिषत्तरुपुष्पप्रकरमकरन्दबिन्दुवर्षवाहिभिः वनविनाशशङ्कितैः अर्घ्यमिवोपपादयद्भिः उपरुध्यमान इव वनमारुतैः उन्निद्र सान्द्रकुसुमकेसराङ्कुरजालजटिलाभिर्भयादुद्गतरोमाञ्च प्रपञ्चाभिः इव उद्भ्रान्तभृङ्गरवगद्गदरुदितेन निषिध्यमान इव गणवीरुद्भिः उद्भिन्नभास्वदमन्दकन्दलावलोकनेनानन्द्यमानः श्वानुगतोऽपि अश्वानुगतः सगजमप्यगजं तद्वनमाससाद। ततश्च केचिदुद्यत्परश्वथा गणपतयः केऽपि दृष्टसिंहिकासुतविक्रमाः शशधराः केऽपि पाशपाणयो जम्बुकदिक्पालाः केऽपि हरिमार्गानुसारिणो बलभद्राः केऽपि चक्रपाणयो मधुसूदनाः केऽपि शिवागमानुवर्तिनो रौद्राः केऽप्याहिताग्नयो विप्रलोकाः केऽपि खण्डिताञ्जनाधरप्रवालाः प्रभञ्जनाः केऽपि उत्खातदन्तिदन्तमुष्टयो निःसृंसाः तस्य पृथिवीपतेराकुलितश्वापदाः पदातयो वनं रुरुध। ततश्च तैः क्रियन्ते विकलभा वननिकुञ्जाः कुञ्जराश्च ध्रियन्तेऽनेकधारयातिपातिनः खड्गाः खड्गिनश्च कृष्यन्ते कूजन्तः कोदण्डदण्डाः दण्डकाश्च विक्षिप्यन्ते परितः शराः शरभाश्च भज्यन्ते तरवस्तरक्षवश्च क्षणेन च पतन्ति पीवरा वराहाः सीदन्ति दन्तिनः विरसं रसन्ति सातङ्का रङ्कवः प्रकाशैलं शैलं भयादारोहन्ति रोहिताः शरसङ्घातघूर्णिता यान्ति महीं महिषाः दुर्गसंश्रयं श्रयन्ते तरिलितनेत्राश्चित्रकाः त्वरिततरं तरन्तीवोत्पतन्तो नभसि निजजवनिर्जिततुरङ्गाः कुरङ्गाः तत्र च व्यतिकरे जाताकस्मिकविस्मयैः किमिदमित्याकर्ण्यमानः सुरैः
सन्त्रासोज्झितकर्णतालचलनान् दिग्दन्तिनः कम्पयन् जन्तूनां जनितज्वरः मृगया कोलाहलः कोऽप्यभूद्येनेदं स्फुटतीव निर्भरभृतं ब्रह्माण्डभाण्डोदरम् राजाप्येकशरप्रहारपातितः मत्तमातङ्गः सर्वतो विहारि हरिहरिण शशक शम्बरवराह हनन हेलया विचरन्नितस्ततस्तरुणतरतमालमञ्जरी जालनीलोद्धुषितस्कन्धकेशरम् ऊर्ध्वस्तब्धकर्णसम्पुटम् अश्वचक्राय क्रुध्यन्तम् आघूर्णितघूर्णमनवरतकृतघनघोरघर्घररवम् उच्छिप्त पुच्छगुच्छम् अभिमुखम् एकस्मिन्नतिसान्द्रभद्र मुस्तास्तम्भभाजि पङ्किलपल्वल प्रदेशे तं शूरसूकरम् अपरमिव दवदहनदग्धाद्रिमद्राक्षीत् दृष्ट्वा च रचितसरसन्धानलाघवो राघव इव राक्षसेश्वरस्य तस्योपरि परिणद्ध विविधपत्रैः पतत्रिभिः अभ्यवर्षत् तत्र च व्यतिकरे इमश्वः पार्श्वेषु प्लवनचतुरः किन्नु नृपतिः शरान्मुञ्चन्नुच्चैश्चलतरकराकृष्टधनुषा हिमालोलः कोलः परिहृतशरः शौर्यरसिको न जानीमस्तेषां कैः परमो वर्ण्यत इति। अपि च अजनिजनितपृथ्वीमण्डलोत्पातकम्पम् किमपि चलितशैलम् द्वन्द्वयुद्धं तयोस्तत् स्खलिततुरगवेगो विस्मयेनैषयस्मिन् दिनपतिरपि शौर्याश्चर्यसाक्षी बभूव। अथ कथमपि नाथं प्रोथियूथस्य जित्वा ज्वरित इव विशालम् सालसः सालमूले सुखमभजत राजा राजमानः श्रमाम्भः कण्यकलितकपोलालोललीलालकेन तत्र च स्थितं श्रममुकुलितनयनारविन्दम् आन्दोलयन्तः कुसुमिततरून् तरलयन्तः शिखिशिखण्डमण्डलानि ताण्डवयन्तः तनुलता पल्लवनिवहान् वहन्तो वहन्निर्झरजलशिशिरशीकरनिकरान् करालयन्तः कुटजकुड्मलानि मकरन्दबिन्दुमुचो मन्दमानन्दयामासुः कम्पितनीपवनाः पवनाः। अनन्तरम् अनवरतकरालकाककौलेयककुलकवलनाकुलितकोलकरिकुरङ्गकण्ठीरवकिशोरदृशत्पृष्ठधाविते परितः परिजने जनितविविधमृगवधूवैधव्याधीन् व्याधान् निवारयितुम् इवान्तरान्तरा प्रसारितकरे मध्यस्थतां गतवति गभस्तिमालिनी सह संवर्धितमृगविनाश शोकभरादिव वनवीरुधां पतत्सु पुष्पलोचनेभ्यो बाष्पेष्विव मध्याह्नोष्ण विलीनमकरन्दविन्दुषु श्रूयमाणेषु वनदेवतानां वनविमर्दोपालम्भेष्विव तरुखण्डोड्डीन विविधविहङ्ग विरुतेषु विघट्टित अर्भककुरङ्गकुटुम्बिनी करुणपूजितव्याजेन अन्यायमिव उत्कुर्वतीषु वनराजिषु इतस्ततः सञ्चरत् चटुलतरतुरङ्गखुरशिखरशिखोत्खातधरणिमण्डलात् वनविनाशवार्तां गगनचरेभ्यः कथयितुम् इव उत्पतिते अम्बरतलम् अकृतपरित्राणे च मूर्छित इव पुनः पुनः पतति भुवि भवनपारावत पतत्रिपत्रधूसरे धूलिपटले सकम्प कपिललापोल्ललन लुलित तरुण मंजरी कुंज निकुंजाद्वेजिते मंजु गुंजति वनान्तरम् अपरमुच्चलिते चंचल चंचरीक चक्रवाले चंक्रमण क्रमेण च संपन्ने सैन्यस्य श्रमावसरे तस्यैव सरस सरल शालद्रुमस्याधस्तान् निषण्णे श्रमभाजि राजन् अकस्मात् कुतो वल्लीवल्कपिनद्धधूसरशिरा स्कन्धे दधद्दण्डकम् ग्रीवालम्बितमृन्मणिः परिकुथत् कौपीनवासा वृषः
एकः कोऽपि पटच्चरं चरणयोर्बद्ध्वाध्वगः श्रान्तवान् आयातः क्रमुकत्वचा विरचितां भिक्षाकुटीमुद्वहन् आगत्य च राजानमवलोक्य सविस्मयमेवमेष चिन्तयाञ्चकार अब्जश्रीसुभगं युगं नयनयोर्मौलिर्महोष्णीशवानूर्णारोमसखं मुखं च शशिनः पूर्णस्य धत्ते श्रियम् पद्मं पाणितले गले च सदृशं शङ्खस्य रेखात्रयम् तेजोप्यस्य यथा तथा स जलधे कोऽप्येष भर्ता भुवः तदेवं विधा खलु महनीया महानुभावा भवन्तीत्येवमवधार्य समुपसृत्य स्वस्ति स्वकान्ति निर्जित मकरध्वजाय तुभ्यम् इत्यवादीत्। राजापि सविस्मयमनागुन्नमित मस्तकः स्वागतप्रश्नेनाभिनन्द्य तीर्थयात्रिक कुतः पृष्टव्योऽसि क्वच कियच्चाद्यापि गन्तव्यम् उपविश विश्रम्य कथय काञ्चिदपूर्वां किंवदन्तीम् अनेकदेशदृश्वानः किल आश्चर्यदर्शनं भवन्तीति न चाकस्मिकं दर्शनमपूर्वः परिचयः स्वल्पा प्रीतिरित्येकमप्याशङ्कनीयम् अपूर्वदर्शनेऽपि न जात्या मणयः स्वां स्वच्छतामपह्नुवते तदेहि मुहूर्तमेकत्र गोष्ठी सुखमनुभवावः इत्येनमवादीत्। असावपि अपूर्वकौतुककथाकर्णनरसिक श्रूयतां यद्येवम् इत्यभिधाय सुखोपविष्टस्यास्य समीपे स्वयमुपविश्य कथयितुम् आरभत। अस्ति स्वर्गसमः समस्तजगतां सेव्यत्वसङ्ख्याग्रणीः देशो दक्षिणदिङ्मुखस्य तिलकः स्त्रीपुंसरत्नाकरः स्मूस्त्यागमहोत्सवव्यसनिभिर्धन्यैरशून्याजनैरुद्देशाः प्रहणीय भावभरिता कं नोत्सुकं कुर्वते कथञ्चासौ न प्रशस्यते यत्र त्रिपुरपुरन्ध्रिरोध्रतिलकहारिणा हरिविरञ्चि चूडामणि मरीचि चक्र चकोर चुम्बित चरण नखचन्द्र रुचि निचयेन भगवता सेव्यते सेव्यतया बहसित कैलाश श्रीः श्रीशैलः शूलपाणिना यत्र च विकच विविध वन विहार सुरभि समीरणान्दोलित कदलीदल व्यजन वीज्यमान निधुवन विनोद खेद विद्राण निद्रालु द्रविड मिथुन सनाथ परिसराः सरस सघन निचुल तल चलत चकोर चक्रवाक पुलक पिंजल मयूर हारित हारिण्यो नाकलोक कमनीयतां कलयन्ति कलम केदार साराः सरस सहकार कारस्कराः कावेरी तीरभूमयः किं बहुना अस्तु स्वस्ति समस्तरत्ननिधये श्रीदक्षिणस्यै दिशे सर्गस्पर्धि समृद्धये हृदय हृद्गोदावरी रोधसे यत्र त्रस्तकुरङ्गकार्भकदृशः सम्भोगलीला भुवः सौख्यस्यायतनं भवन्ति रसिकाः कन्दर्पशस्त्रं स्त्रियः तत्र प्रणत सुरासुर शिरः शोणमरीचिचय वहल कुङ्कुमानुलेप पल्लवित पादारविन्दद्वयस्य क्रौञ्चभिदो भगवतः सुगन्धिगन्धमादनाधिवासिनः स्कन्ददेवस्य दर्शनार्थमितो गतवानस्मि तस्माच्च निवर्तमानेन क्वचिदेकस्मिन्नध्वरोधिनि न्यग्रोधपादपतले दीर्घाध्वश्रान्तेन विश्राम्यता मया श्रूयतां यदाश्चर्यमालोकितम् अतिललितपदविन्याससार साधु सिन्धुरवधूस्कन्धमधिरूढा प्रौढसखी सहायप्राया प्रान्तपतच्चारु चामर मरुन्नर्तितालक वल्लरी कर्णकुवलयालङ्कारधारिणी रुचिर रुचिमच्चरण नूपुरा पुरः सरसराग गान्धर्विक कंठ कंतर विनिस्सरत् सरसगीत प्रेण्ठोलन प्रयोगेषु दत्तावधाना नेत्रे मनान्मीलयन्ती जीयमाण मायूर आतपत्रमण्डला मंडलित मदन चाप चक्रवक्र भूः भूपाल पुत्रिका कापि क्वापि कुतोप्युच्चलिता तदेव न्यग्रोध छाया मंडपमशिश्रियत् ताञ्चालोक्य चिन्तितवानस्मि विस्मितमनाः किं लक्ष्मी स्वयमागता मुररिपोर्देवस्य वक्षस्थलात् कोपात् पत्युरुतावतारमकरोत् देवी भवानी भुवि
श्यामां भोजसदृक्षपक्ष्मलचलन्नेत्रामिमां पश्यतो धातस्तात करोषि किं न वदने चक्षुः सहस्रं मम। अपि च इन्दो सौन्दर्यमास्यं कलयति कमलस्पर्धिनी नेत्रपत्रे कालिन्द्याः कुन्तलाली तुलयति विभवं भव्यभङ्गैस्तरङ्गैः तस्याः किं श्लाघ्यतेऽन्यत् सुभगगुणनिधे काव्यपूर्वैव यस्याः पुष्पेशोर्वैजयन्ती जयति युवजनोन्मादिनी यौवनश्री। अपि च आकारः स मनोहरः स महिमा तद्वैभवं तद्वयः सा कान्तिः स च विश्वविस्मयकरः सौभाग्यभाग्योदयः एकैकस्य विशेषवर्णनविधौ तस्याः स एव क्षमो यस्यास्मिन्नुरगप्रभोरिव भवेज्जिह्वा सहस्रद्वयम्। सापि यथा त्वमिदानीं मामिह पृच्छसि तथा अर्धपथमिलितं कञ्चिदुदीचीनमध्वगम् दक्षिणस्यां दिशि प्रस्थितमादरेण पृच्छन्ती मुहूर्तमिव तत्रैव विश्रमितुमारभत। श्रुतश्चायं मयापि तेन तस्याः पुरः कस्यचिदुदीच्य नरपतेः श्लाघ्यमानस्य कथावशेषालापः। तस्मिन् स्मितमुखे योनियूपदीर्घभुजद्वये एधन्यान्यपतन्येषां कन्दर्पसदृशे दृशः। किं बहुना सा त्वं मन्मथमञ्जरी स चैवा भृङ्गस्तवैवोचितः श्लाघ्यं तद्भवतोः किमन्यदपरं किं त्वेतदाशास्महे भाग्यैर्योग्यसमागमेन युवयोर्मानुष्यमाणिक्ययोः श्रेयानस्तु विधेर्विचित्ररचना सङ्कल्पशिल्पश्रमः। तन्न जाने सकः सुकृती तेन तस्याः श्रवणादेव उल्लसद्बहुलपुलकाङ्कुरोत्तम्भितांशुकायाः पुरो विस्तरेणैवं वर्णितः। न च मयापि विस्मय विस्मृत विवेकेन केयं कस्येयं कुत्र कुतो वा प्रस्थितेति प्रश्नाग्रहः कृतः। केवलमदृष्टपूर्वरूपोत्पन्ना कस्मिक कौतुकातिरेकास्तमित समस्तान्य व्यापारेण एकाग्रतया ग्रहनिरुद्धेन इव अन्धेनेव मूकेनेव मूर्छितेनेव विषविघूर्णितेनेव स्तोभस्तम्भितेनेव गतायामपि तस्यां तेनाध्वनीनेन सा तत्रैव न्यग्रोधतरुतले सुचिरमासितमासीत्। तदायुष्मन्येष कथितः स्ववृत्तान्तः। तस्यां दिशि तया सकल जगज्योत्स्नया अस्मिन्नपि देशे निःशेषजननयन कुमुदेन्दुना त्वया दृष्टेन दृष्टं यद्द्रष्टव्यम् अभूच्च मे श्लाघ्यं जन्म। जाते कृतार्थे चक्षुषी सम्पन्नः सफलः परिभ्रमणप्रयासः। तदिदानीं किमन्यत् अनुमन्यस्व सविषय गमनाय माम् इत्यभिधाय विरंसीत्। राजापि एतदाकर्ण्य चिन्तितवान्। स्त्रीमाणिक्यमहाकरस्य विषयः पान्थोऽप्ययं तथ्यवाग् व्यापारोऽपि विधेर्विचित्ररचनस्तत्किं न सम्भाव्यते। किन्त्वाश्चर्यमदृष्टरूपविभवोऽप्याकर्ण्यमाना सती कान्तेत्युन्नतचेतसोऽपि कुरुते नाम्नैव निम्नं मनः। तथा हि नो नेत्राञ्जलिना निपीतमसकृत् तस्याः स्वरूपामृतम् नो नामान्वयपल्लवोऽपि च मया कर्णावतंसीकृतः। चित्रं चुम्बति चुम्बकास्मकमयो यद्वद्बलाद्दूरतस्तद्वत्तर्जितधैर्यमेतदपि मे तस्यां मनो धावति। सोऽयं दुर्लभेष्वनुरागः पुंसाम् अज्वरमस्वास्थ्यम् अदौर्गत्यं दौस्थ्यम् अविशास्वादनमाकूर्णनम् असाध्वसंस्तम्पनम् अनात्मविक्रयं पारवश्यम् अजरं जाड्यम् अनिन्धनं ज्वलनम् अलग्नग्रहमुन्मादनम् अवात्याघातमुद्भ्रमणम् अमौनं मौक्यम् अहीनश्रुति बाधिर्यम् अनष्टदृष्टिकम् अन्धत्वम् अस्खलितमनोरथं मनस्तम्भनम् अमन्त्र आवेशः सर्वथा नमः सुस्थितजनदुर्जनाय मनोजन्मने यस्यायमेवं विधो व्यापार इत्यवधारयन्नवतार्य सर्वाङ्गेभ्यो भूषणानि तस्मै सदयमदात्। तैस्तैरालापैः स्थित्वा च कञ्चित् समयमिममथ यथा प्रस्थितं पान्थं कथमपि प्रेषयामास।
स्वयमपि तत्कालान्तरालमिलितैर्नक्षत्रैरिव सार्द्र मृगशिरोहस्तैः सश्रवणचित्रकृत्तिकोपस्कर वाहिभिः पापर्धिकपरिजनैरनुगम्यमानो राजा निजावासमयासि ततः प्रभृति च। हृद्योद्यानमरुत्तरङ्गितसरित्तीरे तरुणामधस्तल्पे नल्पसरोजिनी नवदलप्रायेऽपि खिन्नात्मनः धीरस्यापि मनान्मनस्तृणकुटीकोणान्तराले बलाल्लग्नोऽस्येति विभाव्यते परवशैरङ्गैरनङ्गानलः। एवमस्य पुनरपि तदभिज्ञान् पृच्छतः पान्थसार्थान् प्रतिपथमथ यूनो यान्ति तस्य क्रमेण हरचरण सरोजद्वन्द्वमूत्राङ्कमूलेर्मदन मदनिवासा वासराः प्रावृषेण्याः। इति श्री त्रिविक्रमभट्ट विरचितायां दमयन्ती कथायां हरचरण सरोजाङ्कायां प्रथम उच्छ्वास समाप्तः।